मानवति पितरं मोतमातरं प्रिया मानसनो रुद्ररीषः मानस्तोके तनये मानायुषि मानो गोषु मानो अश्वेषु वीरिषः वीरान् मानो रुद्रभामितुदेहि अविष्मन् धर्मसा विधेमते आरान्त गोग्रौत पुरुषज्ञेशैद्वीराय सूर्यमस्मिते अस्तु रक्षातनय च अतिदेव ब्रूह्यता शरणशरणयतुर्भुराः स्तुहि सदं गत्तं सदुवानं मृगन्न भीममुपद्रुमुग्रं व्रजरित्रे सवर्णो रुद्रतो अन्यन्ते अस्मिन्नोपन्तुताः परिणो रुद्रस्य हेतुर्नक्तो परिहेतुष दुर्मतिर्दायोः अवसरमुदुस्तनुष्यमीडुस्तोकतनयाय मृडया मीडुष्टमाशो तमाशो सुमना भव परमे वृक्ष आयुधनिदाय कृत्यमसान आचरपणात्मवृदानिः विकीर्त विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं यण्योपन्तुताः सहस्राणि सहस्रा बाहो स एतयः तासा भीषाणो भगवा प्राचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वदन्वाणि तपसि अस्मिन् तन्नवेऽन्तरिक्षे भवादि नीलग्रीवाशितिकण्ठाः सर्वादः क्षमाचराः नीलग्रीवाशितिकण्ठादिवगुं रुद्रोपश्रिताः ये वृक्षेषु सस्मिञ्चन नीलग्रीवविलोहिताः ये पतनामशिकसकपर्दिनः ये अन्येषु विविधन्ति पात्रेषु विविधो जनान् ये पतां प्रतिरक्षय एलभृतयज्ञितः ये तीर्थानि प्रसरन्ति।